मृडय या ते रुद्रशिवातनोरघोरापापकासिने तया नस्तनुवाचन्तमया गिरिशन्ताभिषाकसे यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताम् गुरुमाहि गुंसे पुरुषम् जगतो शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगत यक्ष्मगुम् सुमना असदो अध्यवोचदधि भक्ता प्रथमो दैव्याभिषको अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुणभुत बभ्रुस्सु मङ्गलः ते चेमागुम् रुद्रा अभितो दिक्षु सिता सहस्रसो वैशागुम्भेणैमहे असव्योपसर्पति नीलग्रे विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भू